वेदान्तवाक्यानि केवलकर्मफलस्य क्षयित्वं ब्रह्मज्ञानस्य च अक्षयफलत्वं दर्शयन्ति। वेदान्तवाक्यानि केवलकर्मफलं क्षयि अस्थिरं ब्रह्मज्ञानस्य यद् फलं तद् अक्षय्यम् इति प्रतिपादयन्ति। इत्यत्र बहूनि प्रमाणानि भगवता अत्र प्रदर्श्यन्ते। तथा च इत्युक्ते किल तथा च इत्यस्य कः अर्थः? कर्मविचारजनित कर्मनिर्णये सति ब्रह्मकाण्डाध्ययन जन्य आपातप्रतीतिः यदा अस्ति तदानीमेव विचारे प्रवर्तते अयं जनः। आपातप्रतीतिः यदि स्थिर निरतिशय फलविषयिणी यदि भवति तदानीमेव तस्य प्रवृत्तिः भवति। यदि आपाततः प्रतीतिरेव अन्यथा भवति तर्हि कोऽपि जनः वेदान्तविचारे न प्रवर्तते। इयमस्ति स्थितिः किल। तर्हि आपातप्रतीतिः वेदान्तवाक्यश्रवणेन ब्रह्मज्ञानस्य अनन्त अक्षय फलकत्वम् एवं कर्मणः क्षयफलकत्वम् इत्यंशे भवति इत्यत्र प्रमाणं वक्तव्यं किल। तानि प्रमाणानि तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते। लोको नाम फलं लोक्यते इति व्युत्पत्त्या लोकः फलं। कर्मणा सम्पादितः लोकः यथा अस्मिन् संसारे क्षीयते तथैव पुण्यचितो लोकः अपि क्षीयते इति। अत्र तद्यथा कर्मचितः इत्युक्तं किल। यथा कर्मचितः इत्यत्र कर्मशब्देन किं कर्म उच्यते? शास्त्रोक्तं कर्म उच्यते उत अस्माभिः क्रियमाणं कर्म उच्यते? प्रश्नः ज्ञायते वा? शास्त्रोक्तं कर्म उच्यते चेत् तदानीं किं भवति? कश्चित् जनः चित्रया यजेत पशुकामः इत्युक्त चित्रायागं करोति। सः पशुः तेन लब्धः क्षयिफलम्। तद्वत् पुण्यचितं यत् फलमस्ति स्वर्गादिफलम् अमुत्र मुष्मिन् लोके यत् फलमस्ति तत्फलमपि क्षीयते इति अर्थवर्णनं क्रियते चेत् युज्यते। परन्तु उपनिषत् कथमस्ति? तद्यथा इह कर्मचितः इत्यस्ति। तद्यथा इह अस्मिन् लोके पुण्यचितः लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इत्युच्यते चेत् युक्तं वर्तते। परन्तु श्रुतिः कथमस्ति? कर्मचितः इत्यस्ति। तर्हि तद्यदि वयं पश्यामः तदा एवं भवति। कर्म नाम सामान्यं कर्म। अस्माभिः कृषिकार्यं क्रियते। कृषिकार्येण यत् फलं भवति तत् फलं तु क्षीयते। तथैव पुण्यचितं फलमपि अमुष्मिन् लोके क्षीयते इति अर्थवर्णनं युक्तमिव भाति। परन्तु तथा वक्तुं न शक्यते। कुतः इति चेत् तत् शास्त्रेण किमर्थं वक्तव्यम्? ऐहिकं यत् फलं वर्तते तत् नश्यति इति शास्त्रेण किमर्थं वक्तव्यम् इति प्रश्नः। तदुपरि प्रश्नः तत् समाधानं भवति। दृष्टान्ततया किल उक्तम्। यथा यदि यच्छब्दयोगः किल वर्तते
दृष्टान्तता लब्धा, अतः एवमेव वक्तव्यम् इति केचित् व्याचक्ष्यते। अन्ये पुनः एवं व्याचक्ष्यते, लोके वेदविहितेन कर्मणा कार्यरीष्ट्यादिना यत् फलं भवति तत्फलं यथा क्षीयते तथैव पुण्यचितमपि फलं क्षीयते इति अन्यैः व्याख्यातम्। परन्तु अन्यस्मिन् पक्षेपि नाम कार्यरीष्ट्यादिः कर्मशब्देन स्वीक्रियते इति पक्षेपि किञ्चित् युक्तता वर्तते। वेदविहितत्व अविशेषेण इति योजनीयम्। वेदविहितत्व अविशेषेपि यथा ऐहिकं फलं क्षीयते तथा आमुष्मिकं फलमपि क्षीयते इति कथने तात्पर्यम् इति वक्तुं शक्यते। एवञ्च उभयथापि व्याख्यानं युज्यते। अत्र अपेक्षितांशः कः? केवलकर्मजनितं फलं क्षयि इति कथने तात्पर्यम्। अन्तवदेवास्य तद्भवति इति अनन्तरं वाक्यम्। तत्र ज्ञानवैधुर्येण क्रियमाणं यत् कर्म तद् अन्तवदेव भवति। यो हवा एतदक्षरं गार्गी अविदित्वा अस्मिन् लोके जुहोति यजते तपस्तप्यते बहूनि वर्षसहस्राणि अन्तवदेवास्य तद्भवति इति वाक्यमुक्तम्। बृहदारण्यकवाक्यम्। किं भवति गार्गी विषये उच्यते, वास्तविकज्ञानं नास्ति चेत् बहुवर्षाणि कश्चित् जनः जुहोति यजते तपः तपति, परन्तु अन्तवदेवास्य अन्तवदेव क्षयीफलकमेव तद्भवति इत्यर्थः। पूर्वोक्तप्रमाणस्य पुण्यचितो लोकः क्षीयते इति कथनेन पुण्यचितः एवं पुण्यचितः लोकः क्षीयते। केवलकर्मणा जायमानं पुण्यचितं फलमपि क्षीयते। केवलकर्मशब्दार्थः मया पूर्वमेव उक्तः। ब्रह्मज्ञानसाहित्येन कर्मानुष्ठानम् इति क्रियते, तद् उपासनार्थम् उपयुज्यते। प्रपन्नानां तावत् उत्तरकार्ये उपयुज्यते, उत्तरकृत्यम् इत्युच्यते। इदानीं वयं सर्वे प्रपन्नाः, अस्माभिः क्रियमाणम् अग्निहोत्रादिकर्म किं भविष्यति? तद् निष्फलं वा? निष्फलं नास्ति। तद् यदुद्देश्येन तत् क्रियते तद् उद्देश्यम् अवश्यं फलम्। भगवत्प्रीत्यर्थं क्रियते, भगवान् प्रसन्नो भवति, तावदेव। न ह्यध्रुवैः प्राप्यते ध्रुवं तत् इति वाक्यम्। अध्रुवैः अस्थिरैः ध्रुवं फलं तु न भवति। प्लवाक्येते अदृढा यज्ञरूपाः अष्टादशोक्तम् अवरं येषु कर्म इति मुण्डकोपनिषदि एते अदृढाः प्लवाः एतैः तत्र अस्माभिः पारं गन्तुं न शक्यते, परं पारं प्राप्तुं न शक्यते इति। परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्त्यकृतस्य सः तद्विज्ञानार्थं सः गुरुमेवाभिगच्छेत् श्रोत्रियं ब्रह्मनिष्ठम्। इदं वाक्यं तु मुण्डकोपनिषदि वर्तते, अत्यन्तं मुख्यं वाक्यं। जिज्ञासाधिकरणस्य विषयवाक्यमपि इदं। तत्र जनः कर्मचितान् लोकान् फलविशेषान् परीक्ष्य ब्राह्मणः तत्र अधीतसाङ्गशशिरस्य वेदः यः सः निर्वेदमायाति, तस्य निर्वेदः भवति।
मीमांसा न्यायादि परिशीलनं कृत्वा यः ब्राह्मणः अत्यन्तं निर्वेदम् आयात् प्राप्नोति किमिति निर्वेदस्वरूपं नास्ति अकृतकृतेन अकृतः नाम नित्यपदार्थः नित्यः मोक्षः कृतेन अनित्येन तु न भवति तद्विज्ञानार्थं सः गुरुमेवाभिगच्छेत् तद्विज्ञानार्थं तर्हि नित्यफलं येन भवति तत् ज्ञातुं सः गुरुम् अभिगच्छेदेव नियमविधिरयं निश्चितो नीतिविद्भिः इति अधिकरणसारवण्यम् एवं नियमविधि गुरुम् अभिगच्छेदेव गुरुमेव अभिगच्छेत् इति अत्र तात्पर्यं नास्ति गुरु अभिगमनं कर्तव्यमेव कथं सा कुर्यात् समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठं समित्पाणिः समिति इति उपलक्ष्यं तत्र वेदान्तशास्त्र अध्ययनार्थं रिक्तपाणिस्तु भवेयात् राजानं दैवतं गुरुमिति शास्त्रविहितरीत्या तेन रिक्तपाणित्वेन न गन्तव्यं रिक्तपाणित्वेन न गन्तव्येन तेन कथं गन्तव्यं समित्पाणिः प्राचीनकाले ऋषयः तत्र समिदादिकं नाम समिधः दर्भान् अन्यादशपदार्थान् यज्ञोपकरणपदार्थान् उपयुज्यते स्म तत्र गुरोः येन वस्तुना उपयोगः भविष्यति तादृशवस्तूनि तेन तत्र दातव्यानि भवन्ति समित्पाणिः इति उपलक्ष्यं समिति उपलक्ष्यं समित्पाणिः कम् अभिगच्छेत् श्रोत्रियं श्रुतवेदान्तम् वेदान्तश्रवणं यस्य अस्ति श्रोत्रियशब्दस्य अन्यः अर्थः भाटदीपिकायाम् उक्तः वर्तते एकां शाखाम् अधीत्य श्रोत्रियः इत्यपि अर्थः वर्तते परन्तु अत्र अर्थः श्रुतवेदान्तं वेदान्तश्रवणं येन कृतं तस्य सविधे गन्तव्यम् अतः अयं साङ्गसशिरस्य वेदः यः गच्छति तादृशमेव सः किमर्थं तत्र अभिगच्छेत् अनेन अज्ञातांशः तेन ज्ञातः स्यात् श्रुतवेदान्तम् अभिगच्छेत् श्रुतवेदान्तः सः ब्रह्मनिष्ठो नास्ति अब्रह्मनिष्ठः भवति चेत् तस्य विधेन गन्तव्यं सः तत्र गच्छेत् तस्मै यः गच्छति तस्मै सः विद्वान् तस्मै उपसन्नाय सम्यक् प्रशान्तचित्ताय समान्विताय प्रशान्तचित्तः नाम शमः बहिरिन्द्रिय नियमनं प्रशान्तचित्तः इत्यत्र अन्तरिन्द्रियनियमनम् उक्तमस्ति अत्र शमः अन्तरिन्द्रियनियमनं दमः बहिरिन्द्रियनियमनम् इति तत्र विभागः कर्तव्यः तत्र कैश्चित् एवम् उच्यते दमः अन्तरिन्द्रियनियमनं शमः बहिरिन्द्रियनियमनम् इत्यपि उच्यते तत्र तु महान् विचारः नास्ति सर्वेन्द्रिय उपरमः अपेक्षितः अत्र प्रशान्तचित्ताय इत्यनेन अन्तरिन्द्रियनियमनम् उच्यते चेत् समान्विताय इत्यनेन बाह्येन्द्रियनियमनं वक्तव्यम् किं सः किं सः कुर्यात् प्रोवाच प्रब्रूयात् तत्र छान्दसः प्रोवाच इति प्रयोगः प्रब्रूयात् तस्मै प्रब्रूयात् किं प्रब्रूयात् ब्रह्मविद्यां तत्त्वतः ब्रह्मविद्यां प्रब्रूयात् ब्रह्मविद्यां किमर्थं प्रब्रूयात् येन अक्षरं पुरुषं सत्यं वेद तत्त्वतो वेद तत्र अन्वयमपि कर्तुं शक्यते सत्यम् इत्यनेन गुणतः अविकारः विवक्षितः अक्षरम् इत्यनेन स्वरूपतः अविकारत्वम् उक्तम् न क्षरतीति अक्षरं स्वरूपतः विकारो नास्ति सत्यम् अक्षरं येन
सः वेद तत्त्वतो वेद अत्र येन इत्यस्ति येन ब्रह्मविद्यया इति कथं येन इत्युक्तम् चेत् विज्ञान अभिप्रायेण येन इत्युक्तम् ब्रह्मविद्यया इति वक्तव्यं येन इति कथनं ये अथवा एवम् अर्थः येन विज्ञानेन अक्षरं पुरुषं तत्त्वतो सत्यं तत्त्वतो वेद तां ब्रह्मविद्यां प्रब्रूयात् रोवाचे इति लिट् अस्ति चेदपि छन्दसि लुक् लिङ् लिटः इति सूत्रेण अत्र लिट् भवति लिङ्गस्य ब्रह्मविदाप्नोति परं तत्रापि विति शब्दः वर्तते न पुनः मृत्यवे तदेकं पश्यति यः जनः तदेकं पश्यति ब्रह्म पश्यति सः मृत्यवे पुनः न भवति मृत्युर्नाम संसारः मृत्युर्नाम प्रमादः प्रमादं वै मृत्युमहं ब्रवीमि इत्यस्ति संसारः न पश्यो मृत्युं पश्यति इत्यपि पश्यः इति औणादिकः प्रत्ययः पश्यः नाम द्रष्टा इत्यर्थः द्रष्टा जनः मृत्युं न पश्यति सस्वराट् भवति सः यः तावत् ब्रह्मज्ञानी वर्तते सः स्वराट् अकर्मपश्यो भवति तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते अयनाय इति तमेवं विद्वान् अमृतः इह भवति तं भगवन्तम् एवं पुरुषोत्तमं तस्मिन् प्रकरणे तस्मिन् इदं तु तैत्तिरीय आरण्यके वर्तते तमेवं विद्वान् अमृत इह भवति इति तैत्तिरीय आरण्यके वर्तते पुरुषसूक्ते वर्तते इति वयं वदामः इदं तु पुरुषसूक्तं तैत्तिरीय आरण्यके वर्तते तत्र तमेवं विद्वान् अमृत इह भवति तत्पुरुषं यः एवं विद्वान् एतादृशप्रकारेण जानाति जगत्कारणत्वादिना जानाति पूर्वं किमुक्तं सहस्रशीर्षः पुरुषः इत्यारभ्य तस्य जगत्कारणत्वम् उक्तं छन्दादिन्द्रियकिरे तस्मात् यजुस्तस्मात् जायत इति सर्वकारणत्वम् उक्तं वेदाहमेतं पुरुषं महान्तम् इत्युक्तं तमेवं विद्वान् अमृते तर्हि तं पुरुषं यः विद्वान् भवति सः अमृतः भवति इह अमृतः भवति इत्यस्य कोऽर्थः इह अस्मिन्नेव जन्मने अमृतः अमृतो भवति मुक्तो भवति किं भवति जीवन्मुक्तिरुच्यते वा नास्ति इह अमृतो भवति मुक्तः भवति नाम विशदतमज्ञानवान् भवति यतः मुक्तः सर्वज्ञः भवति अयं सर्वज्ञो न भवति परन्तु इङ्गे तिरुन्देर्तु इळुकोट्रन् इत्युक्तं किल तद्रीत्या विशिष्टभगवदनुभवे भविष्यति यावत्पर्यन्तं दर्शनसमानाकारज्ञाननिष्पत्तिः न भवति तावत्पर्यन्तं कष्टं भवति दर्शनसमानाकारज्ञानं यदा निष्पद्यते तदानीं भगवती एव सः स्वतः भूत्वा मुक्तसदृशो भवति मुक्तैश्वर्य दिनप्रभातसमया सत्यम् इति रहस्यत्रयसारे उक्तं मुक्तैश्वर्यमिति महदैश्वर्यं तत् अतिरिक्त भवितुम् अर्हति परन्तु मुक्तैश्वर्यम् इति दिनं चेत् इदानीं यद्भवति तत् प्रभातसमये प्रभातकालः भवति चेत् मुक्तैश्वर्यं दिनं भवितुमर्हति इति तत्र उक्तमस्ति किमर्थं मया उच्यते जीवन्मुक्तिः अत्र नोक्ता इति नान्यः पन्थाः अयनाय विद्यते अन्यः उपायः नास्ति ज्ञानाद्विना अन्यः उपायः नास्ति ज्ञानादेव मोक्षः अस्माकं सिद्धान्ते
पृथगात्मानं प्रेरितारञ्च मत्वा जुष्टस्ततस्तेन अमृतत्वमेति इति। पृथगात्मानं आत्मानं जीवात्मानं प्रेरितारञ्च पृथग् मत्वा नाम भिन्न गुणकत्वादिना मत्वा जुष्टः प्रीतिविषयीभूतः तेन भगवतः प्रीतिविषयः सन् तेन भगवता अमृतत्वमेति। अत्र केचित् वदेयुः अस्माकं मोक्षस्य कारणं किम् इति पृष्टे समस्तमपि श्रीभाष्यम् उपासनमेव विद्यैव मोक्षसाधनम् इति परन्तु रहस्यग्रन्थादिषु किम् उक्तमस्ति मोक्षकारणं किम् इति पृष्टे किं वदन्ति भगवान् एव मोक्षकारणं वदन्ति किल तर्हि विरोधः भवति किल कुत्रापि तथा भगवान् मोक्षकारणमपि अत्र नोक्तम् चेत् भाष्यकारेण सर्वदा उक्तमेव भगवान् मोक्षं प्रददाति इति अत्र उक्तमेव नोक्तमिति न बहुवारं नोक्तं यथा रहस्यग्रन्थे उक्तम् अस्ति एकवारम् उक्तं चेदपि तत् पर्याप्तं भवति। तर्हि किमर्थं भगवता तत्र निर्भरः न कृतः इति चेत् इदं शास्त्रम् उपनिषत्शास्त्रम् उपनिषदि उपासनस्यैव मोक्षप्रदत्तं साक्षादुक्तं परन्तु अनेन उपासनेन वशीकृतः भगवान् मोक्षं ददाति इत्यपि उपनिषदेव वेद्यम्। भगवतः वशीकरणं कथं भवितुमर्हति इति अस्माभिः ज्ञातव्यं किल। भगवान् ददाति इत्युक्तौ भगवान् ददाति तर्हि इदं शास्त्रं व्यर्थम्। इदं शास्त्रम् अनावश्यकं भवेत्। तर्हि भगवान् कदा ददाति उपासनेन वशीकाय सत्येव ददाति। अतः एवम् अस्माभिः चिन्तनीयम्। रहस्यग्रन्थादिषु तत्रैव निर्भरः कृतः। अन्योपि विषयः रहस्यग्रन्थाः तावत् सरलरूपेण सिद्धान्तप्रतिपादकाः तत्र स्त्रीप्रभृतीनामपि तत्र यथा ज्ञानं भवेत् सिद्धान्तज्ञानं भवेत् तदर्थम् आगताः रहस्यग्रन्थाः। स्त्रीशूद्राणां तावत् वेदान्ते अधिकारः नास्ति। अधिकारः नास्ति चेत् तत्र कठिनतया उक्ताः विषयाः तत्र सरलीकृताः। इतः परं लघुपूर्वपक्ष लघुसिद्धान्तघट्टः आरभ्यते। ननु च साङ्गवेदाध्ययनादेव कर्मणां स्वर्गादिफलत्वं स्वर्गादीनां च क्षयित्वं ब्रह्मोपासनस्य अमृतत्वफलं च ज्ञायते एव इति अयं ग्रन्थः। साङ्गवेदाध्ययनं कृतं। साङ्गवेदाध्ययने कृते कर्मकाण्डाध्ययनमपि कृतं ब्रह्मकाण्डाध्ययनमपि कृतम्। अध्ययनकाले एव तेन ज्ञातं ब्रह्मज्ञानम् अमृतफलकम् इति ज्ञातम्। तर्हि सः जनः साक्षादेव ब्रह्मविचारे प्रवर्तितः। कर्मविचारं कृत्वा ब्रह्मविचारे किमर्थं प्रवर्तते? साङ्गवेदाध्ययनादेव कर्मणां स्वर्गादिफलत्वं स्वर्गादीनां च क्षयित्वं ब्रह्मोपासनस्य अमृतत्वफलत्वं च ज्ञायते एव। अनन्तरं मुमुक्षु ब्रह्मजिज्ञासायामेव प्रवर्ततां। किमर्थं धर्मविचारापेक्षा निष्ठाबुद्धिः कर्तुं न शक्यते। सिद्धान्तः एवं वर्तते। अर्थशब्दस्य अर्थः कर्मविचारानन्तरम् इत्यस्ति। तत् कथं सङ्गच्छति? तर्हि मध्ये प्रश्नः क्रियते, तर्हि शारीरिकमीमांसायामपि न प्रवर्तताम्। साङ्गवेदाध्ययनादेव ब्रह्मज्ञानम् अमृत अक्षयफलकमिति ज्ञातं किल। तर्हि शारीरिकमीमांसायां न प्रवर्तते इति प्रतिबन्धिः क्रियते। सत्यम् इति वदति। सत्यमिति अर्धाङ्गीकारः। तत्
अर्थः न ज्ञायते वा? एकः संशयः अस्ति। विचारस्य फलं कर्तुं ब्रह्म नित्यफलम् इति आपातरीत्या ज्ञातुं शक्यते, परन्तु तस्य प्रापणं कथम् इति आकाङ्क्षा वदामि। स्वयमेव भगवता अत्र विवरिष्यते, इदमेव तत्र विवरिष्यते। तत्र सत्यम् इत्यनेन आपातप्रतीतिः विद्यते एव इति कोऽर्थः। आपातप्रतीतिः विद्यते, कस्मिन् अंशे अभ्युपगमः, कस्मिन् अंशे अनभ्युपगमः इति चेत् ब्रह्मविचार नैरपेक्ष्यांशे अनभ्युपगमः। किं भवता उक्तं? ब्रह्मविचारं विनापि सः तत्र किं भवतु उपासनादिषु प्रवर्तताम्। ब्रह्मविचारः कुतः इति पृष्टं किल। ब्रह्मविचारस्य अपेक्षा अस्ति इत्यत्र तु अनभ्युपगमः, अपेक्षा नास्ति इत्यत्र अनभ्युपगमः। आपातप्रतीतिः अस्ति इत्यत्र तु स्वीकारः। ब्रह्मविचार नैरपेक्ष्ये कुतः अनभ्युपगमः इति चेत् ब्रह्मविचारः यदि न क्रियते तर्हि संशयविपर्ययो तु न गच्छतः। तदेव वदति न्याय तथापि न्यायानुगृहीतस्य वाक्यस्य अर्थान् निश्चायकत्वात् आपातप्रतीतोऽप्यर्थः संशयविपर्ययो नातिवर्तते। आपाततः प्रतिपन्नः अर्थः संशयविपर्ययो तु भवतः। तत्र वेदान्तशास्त्र अध्ययनं यदि क्रियते, वेदान्तशास्त्र अध्ययनं नाम वेदान्तवाक्यार्थज्ञानं यदि भवति तदानीमेव सर्वमपि ज्ञायते। उपासनं कथं कर्तव्यं, केन कर्तव्यं, सर्वं तत्रैव अस्ति। तत्र संशयः न भवति। परन्तु कुत्र संशयः भवति? ज्ञाते अंशे इदं युक्तं वा न वा इति संशयः भवितुमर्हति। परस्परविरोधः भवति इति मन्यता। नेह नानास्ति किञ्चन इत्येकं वाक्यं वर्तते, पृथगात्मानं प्रेरितानि च मत्वा इति अपरं वाक्यं वर्तते। तयोर्वाक्योर्दर्शने संशयः भवति अस्ति। उभयोरपि प्रामाण्यं न भवति किल। तर्हि तु मीमांसा कर्तव्या भवति। अतः तन्निर्णयाय वेदान्तवाक्यार्थनिर्णयाय वेदान्तवाक्यविचारः कर्तव्यः इति सिद्धान्ती यदि वदति तर्हि पूर्वपक्षी वदति तथैव धर्मविचारोऽपि कर्तव्यः इति पश्यतु भवान्। तथा तथैव धर्मविचारोऽपि क्रियताम्, धर्मविचारोऽपि तथैव कर्तव्यः इति भवति। ननु च ब्रह्मजिज्ञासा यदेव नियमेन अपेक्षते तदेव पूर्ववृत्तं वक्तव्यम्। अत्र कश्चित् प्रश्नः। तथैव अतः तन्निर्णयाय वेदान्तवाक्यविचारः कर्तव्यः इति यदि उच्यते इति पर्यन्तं पूर्वपक्षः। तथैव धर्मविचारोऽपि कर्तव्यः इति पश्यतु भवान्। ननु इत्यारभ्य ज्ञातत्वादिति पर्यन्तं ननु इत्यारभ्य ज्ञायते एव इति पर्यन्तं पूर्वपक्षः। किमर्थं धर्मविचारापेक्षा इति पर्यन्तं पूर्वपक्षः। एवं तर्हि इति पुनः सिद्धान्तः। सत्यम् इति तु तस्य समाधानं। पुनः तथैव धर्मविचारोऽपि कर्तव्यः इति पश्यतु भवान्। यतः धर्मविचारोऽपि नाम अनेन धर्मविचारः न कृतः, आपाततः धर्मज्ञानमस्ति। तस्य संशयः भवति, भोः अक्षय्यं भवति चातुर्मासयाजिनः सुकृतं भवति इति चातुर्मासयागः अनुष्ठीयते चेत् अक्षय्यं फलं भवति इति उक्तमस्ति। तर्हि तद्भवति वा इदं भवति वा? तत्रापि संशयविपर्ययो भवतः। तन्निर्णयार्थं धर्मविचारं सः करोत्येव। यतः कर्मणापि अनन्ताक्षयफलकत्वं कर्मकाण्डे उक्तम्। अनन्तरं भवा पारमक्षय्यं लोकं जयति इत्यस्ति नाचिकेत उपाख्याने। ननु च
ब्रह्मजिज्ञासा यदेव नियमेन अपेक्षते तदेव पूर्ववृत्तं वक्तव्यं लघुपूर्वपक्षग्रन्थः। अत्र पृच्छति इतः परं पूर्वपक्षः एव किञ्चित् दूरं पूर्वपक्षः। सः पृच्छति ब्रह्मजिज्ञासा यदेव नियमेन अपेक्षते तदेव पूर्ववृत्तं वक्तव्यम्। तत्र एवकारद्वयं वर्तते। प्रथम एवकारः यदेव नियमेन अपेक्षते इत्यत्र नियमेन अपेक्षितत्वं विवक्षितभिन्ने नास्ति। यदेव नियमेन अपेक्षते विवक्षितभिन्ने नियमेन अपेक्षितत्वं नास्ति। यदेव नियमेन अपेक्षितम् इत्यनेन किम् उक्तम्? यद् एव नियमेन अपेक्षते ब्रह्मजिज्ञासा नाम नियमेन अपेक्षितत्वं विवक्षितभिन्ने नास्ति इति कथनार्थं प्रथम एवकारः। तदेव पूर्ववृत्तं वक्तव्यम् इत्यनेन नियमेन अपेक्षितं यद् तद्भिन्नं पूर्ववृत्तं न भवति इति द्वितीय एवकारेण उच्यते। अयम् आशयः यदेव नियमेन अपेक्षते इत्यनेन नियमेन अपेक्षितत्वांशः तत्र एवकारेण न व्यवच्छिद्यते। नियमेन अपेक्षितभिन्नं न व्यावर्त्यते। अत्र नियमेन अपेक्षितभिन्नम् अत्र न व्यावर्त्यते। ज्ञातं वा? नियमेन अपेक्षितभिन्नम् अत्र न व्यावर्त्यते। अत्र किं व्यावर्त्यते? अत्र किं व्यावर्त्यते इति चेत् यदेव नियमेन अपेक्षते इति कथनेन मम किञ्चित् विवक्षितमस्ति। तद्भिन्नं नियमेन अपेक्षितं नास्ति। तद्भिन्नं नियमेन अपेक्षितं नास्ति। य एव मम प्रियः तमेव आनय इति अहं वदामि चेत् य एव इत्यत्र एवकारेण प्रियभिन्नः न व्यावर्त्यते। विवक्षितभिन्नः प्रियः न भवति। विवक्षितभिन्ने प्रियत्वव्यावृत्तिः क्रियते मया। य एव मम प्रियः स एव आनेतव्यः इत्युक्तौ प्रियः मम कश्चित् अस्ति, सः मम विवक्षितः एव, विवक्षितभिन्नः प्रियः नास्ति। तमेव आनय इत्युक्तौ प्रिय एव आनेतव्यः। मया मम विवक्षितभिन्ने प्रियत्वं वारितं पूर्वं। तर्हि प्रियः कः इति ज्ञातं प्रथमवाक्येन। द्वितीयवाक्येन प्रियभिन्ने आनयन कर्मत्वं वार्यते। कोऽपि व्यवच्छेदः तद्विषये विचारः इदानीं मास्तु। तत्र अन्त्यर्थः सम्यक् ज्ञातव्यः। यतः टीकायाम् उक्तः विषयः उभयत्रापि अन्ययोगव्यवच्छेदः एव। अन्यः कः, अन्ययोगः इत्यत्र अन्यः कः इत्यत्र विचारः। एतदेव वैशिष्ट्यं श्रुतप्रकाशिकायाः। एतादृशव्याख्यानानि अस्माभिः अत्यन्तश्रद्धया अवलोकनीयानि। न धर्मविचारापेक्षा ब्रह्मजिज्ञासायाः। तत्र ब्रह्मजिज्ञासायाः धर्मविचारापेक्षा नास्ति। तर्हि किम् उच्यते? नियमेन अपेक्षितत्वं विवक्षितेतरस्मिन् वर्तते इति वदति। विवक्षित इतरस्मिन् विवक्षितः धर्मविचारः। धर्मविचारभिन्ने नियमेन अपेक्षितत्वं तत्र नास्ति। न धर्मविचारापेक्षा ब्रह्मजिज्ञासायाः इति ग्रन्थेन किम् उच्यते? तत्र नियमेन अपेक्षितत्वमेव तत्र नास्ति। नियमेन अपेक्षितभिन्नं न अत्र उपादेयं किल।
इदं नियमेन अपेक्षितं भिन्नम् अस्ति। धर्मविचारः नियमेन अपेक्षितो न। पश्यन्तु, मया तदर्थमेव उक्तम्, अत्र आपाततः पङ्क्त्यर्थवर्णने क्लेशः कोऽपि नास्ति, परन्तु टीकानुसारेण उच्यते चेदेव खलु भाष्यं। तथा उच्यते चेत् क्लेशः भवति किल। अधीतवेदान्तस्य अनधिगतकर्मणोऽपि वेदान्तवाक्यार्थविचारोपत्ते धर्मविचारापेक्षां विनैव ब्रह्मजिज्ञासा प्रवर्तते। कश्चित् अधीतवेदान्तः कर्मज्ञानं तस्य नास्ति, परन्तु वेदान्तवाक्यार्थविचारः तस्य भवितुमर्हति। तत्र वदति, सिद्धान्ती पृच्छति, भोः उद्गीत उपासनम् इति अस्ति। उद्गीतः इति कश्चित् साम्नो भागः, तत्रापि आगतं वा उद्गीतविषये। साम्नः पञ्चभागाः भवन्ति। तत्र प्रस्तावः, उद्गीतः, प्रतिहारः, उपद्रवः, निधनम् इति साम्नः पञ्चभागाः इति उच्यते। भक्तिः इत्यपि उच्यते। भागः इत्युक्तौ तत्र घञन्तशब्दः, भक्तिः इत्युक्तौ तिङन्तशब्दः। तत्र उद्गीतः इति द्वितीयः भागः साम्नः, तस्य उपासनं कर्तव्यम् इति। तत्र उद्गीतस्य प्रणवपूर्वं गानम् उक्तमस्ति। उद्गीतस्य पश्यन्तु, प्रस्तावस्य उपासनं किम् इत्युच्यते। प्रणवपूर्वकम् उद्गीतस्य उपासनं कर्तव्यम् इति कुत्र विहितमस्ति? वेदान्तेषु विहितमस्ति, छान्दोग्ये विहितमस्ति, बृहदारण्यके विहितमस्ति। छान्दोग्ये उद्गीत उपासनमस्ति, बृहदारण्यकेपि अस्ति, वाजसनेयके अस्ति, कथम् अस्ति इति विचारः क्रियते। छान्दोग्ये तु अस्ति। उद्गीत उपासनं वेदान्तेषु उक्तमस्ति। कर्मांग आश्रयाणि, कर्मांग आश्रयाणि इत्यत्र कर्म ज्योतिष्टोमं, तदङ्गं ज्योतिष्टोमे एव सामगानं भवति, तत्र उद्गाता भवति। इष्टिषु सामगानं नास्ति, कर्म ज्योतिष्टोमः, तदङ्गम् उद्गीतः, तदाश्रयाणि तद्विषयकाणि इत्यर्थः। कर्मांगम् आश्रयः येषान्ते कर्मांगाश्रयाणि उपासनानि अत्रैव चिन्त्यन्ते। अत्रैव नाम वेदान्ते, वेदान्तशास्त्रे चिन्त्यन्ते। तर्हि कर्मज्ञानं यस्य नास्ति तस्य उद्गीतज्ञानं नास्ति, उद्गीतज्ञानं यस्य नास्ति सा उद्गीतविषयक उपासना वेदान्तशास्त्रे कथं चिन्तयितुं शक्नोति। तत्र वदति, अनभिज्ञो भवान् शारीरिकशास्त्रविज्ञानस्य, अत्र व्याख्यानं कुर्युः, अनभिज्ञो भवान् शारीरिकशास्त्रविज्ञानस्य इत्यत्र अनभिज्ञः इत्यत्र ज्ञाधातुरस्ति, विज्ञानस्य इत्यत्र ज्ञाधातुरस्ति। ज्ञानस्य ज्ञानम् अत्र उच्यते वा, निषिध्यते वा? नास्ति। अतः एवं वक्तव्यं, शारीरिकशास्त्रविज्ञानस्य भवान् आधारो नास्ति इति अर्थवर्णनं कैश्चित् क्रियते। तथा न कर्तव्यम्। शारीरिकशास्त्रे उक्तं यद् विज्ञानम् उपासनं तस्य भवान् अनभिज्ञः, तस्य ज्ञानं भवतः नास्ति। अस्मिन् शास्त्रे अनाद्यविद्याकृत विविध भेद दर्शन निमित्त जन्म जरा मरणादि सांसारिक दुःखसागर निमग्नस्य निखिल दुःख मूल मिथ्याज्ञान निवर्हणाय आत्मैकत्व विज्ञानं प्रतिविपादयिष्यति। अस्मिन् शास्त्रे अनादि अविद्याकृत विविध भेद दर्शन, अनादि अविद्यया विविध भेद दर्शन भवति। भेददर्शनं ज्ञायते वा? अयं रामः,
अयं कृष्णः अयं गोविन्दः अयं घटः अयं पटः इदमेव भेददर्शनम् एतादृशभेददर्शनं कुतः भवति अविद्यया भवति तादृशभेददर्शनेन किं भवति जन्म जरामरणादि सांसारिकदुःखसागरो भवति किल भेददर्शनं यावत्पर्यन्तं भवति तावत्पर्यन्तं दुःखं भवति सर्वं ब्रह्ममयम् इति ज्ञायते चेत् ब्रह्म सत्यं जगन्मिथ्या इति यदि ज्ञायते तर्हि तस्य दुःखस्य का प्रसक्तिः सर्वं ब्रह्ममयम् इति यः जानाति तस्य को मोहः एकत्वम् अनुपश्यतः इति श्रुतिः वदति एकत्वं यः पश्यति तस्य मोहस्य का वार्ता तादृश सांसारिकदुःखसागरनिमग्नस्य निखिलदुःखमूलं यदि मिथ्याज्ञानं तस्य निवर्हणाय नाशनाय आत्मैकत्वविज्ञानं प्रतिविपादैषितम् तत्र आत्मैकत्वज्ञानं तत्र प्रतिविपादैषितं प्रतिपादयितुम् इष्टम् आत्मैकत्वविज्ञानं प्रतिविपादैषितम् आत्मैकत्वज्ञानं प्रतिविपादैषितं प्रतिपादयितुम् इष्टम् तत्र प्रश्नः आत्मैकत्वं किल प्रतिविपादैषितम् आत्मैकत्वम् इत्यस्य कोऽर्थः आत्मभेदाभावः आत्मैकत्वं नाम आत्मनाम् एकत्वम् इति नार्थः तर्हि आत्मभिन्नम् अचिद्वस्तु अस्ति इत्यर्थो वा आत्मभेदाभाव आत्मभिन्नं वस्तु किञ्चिदपि नास्ति इति तत्र आत्मैकत्वविज्ञानं प्रतिविपादैषितम् इत्यस्ति किल आत्मैकत्वविज्ञानं प्रतिविपादैषितम् इति कुतः उक्तम् चेत् कीदृशम् आत्मैकत्वविज्ञानं भेदनिवर्तकम् इति वक्तव्यं किल अतः आत्मैकत्वविज्ञानं प्रतिविपादैषितम् इति लिखितम् आत्मैकत्वं प्रतिविपादैषितम् इति चेत् पूर्ववाक्यविरोधः भवति मिथ्याज्ञाननिवर्हणाय आत्मैकत्वं प्रतिविपादैषितम् इत्युक्तौ मिथ्याज्ञाननिवर्हणाय आत्मैकत्वं कथं तत्र समर्थं भवति आत्मैकत्वं वस्तुतः वर्तते अद्वैतं परमार्थः अद्वैतं वर्तते एव तर्हि अद्वैतेन मिथ्याज्ञानं तु न निवर्तते निवर्हणहेतुभूतं यत् आत्मैकत्वविज्ञानं तत् प्रतिविपादैषितम् इति एकः अर्थः अथवा निवर्हणाय प्रतिविपादैषितम् इति अन्वयः यदि स्वीक्रियते निवर्हणाय आत्मैकत्वविषयकप्रतिपत्त्यनुकूलं व्यापारः क्रियते इत्यपि वक्तुं शक्यते परन्तु अत्र विज्ञानम् इति शब्दः वर्तते इति कृत्वा कीदृशं विज्ञानम् कीदृशं विज्ञानं मिथ्याज्ञाननिवर्हणाय कारणं भवितुमर्हति इति विशिष्य वक्तव्यम् यतः विज्ञानं बहुविधं वर्तते ध्यानरूपं वा श्रवणरूपं वा मननरूपं वा वाक्याज्जायमानशाब्दबोधमात्रं वा बहु तत्र विप्रतिपत्तिरस्ति किल अस्य हि भेदावलम्बी कर्मज्ञानं को उपयुज्यते कर्मज्ञानं भेदावलम्बिनां भेदविषयकम् तत्र पङ्क्तिः कथमस्ति अस्य हि भेदावलम्बी कर्मज्ञानं प्रच्युतविरुद्धमेव अनन्तरं गीतादिविचारस्तु कर्मशेषभूत एव ज्ञानरूपत्व अविशेषः इहैव क्रियते स तु न साक्षात् सङ्गतः अतः यत्प्रधानं शास्त्रं तदपेक्षितमेव पूर्ववृत्तं किमपि वक्तव्यम् तत्र
प्रत्युत विरुद्धमेव इति वदति। कः विरोधः? भेदविषयकं कर्मज्ञानम्, आत्मैकत्वविज्ञानं मोक्षसाधनम्। आत्मैकत्वविज्ञानं मोक्षसाधनम् इति वेदान्तशास्त्रेण अवगन्तव्यं चेत् कर्मविचारेण किं प्रयोजनं? तत् विरुद्धम् इति उच्यते। विरुद्धं नाम कर्मविचारः क्रियते, कर्मज्ञानं भवति। कर्मज्ञानं भवति चेत् किं भवति? अनन्तरं कर्मानुष्ठानं करोति। कर्मानुष्ठाने सति किं भवति? पुण्यादिकं भवति। पुनः किं भवति? संसारो भवति। तत्र द्वैतवासनां तत्र किं भवति? अधिकीकरोति। द्वैतवासनां प्रवर्धयति कर्मज्ञानम् इति एकः विरुद्धत्वम् इत्यस्य एकः अर्थः। कर्मज्ञानानन्तरं कर्मानुष्ठानद्वारा द्वैतवासनायाः आधिक्यं सम्पादयति कर्मज्ञानम् इति एकः अर्थः। अथवा तावान् श्रमः कुतः? कर्मज्ञानमेव द्वैतवासनां वर्धयति। कर्मज्ञानं नाम किं? कर्मणः सविस्तरं ज्ञानम् इष्टिः भवति। तत् 10 यज्ञायुधानि भवन्ति। स्वस्य कपालानि चाग्निहोत्र अवनीच शूर्पञ्च कृष्णाजनञ्च संम्याचोलोकनञ्च मुसलञ्च दिशत्वोपला चैतानि वै 10 यज्ञायुधानि इति वदति। तर्हि पश्यन्तु, 10 यज्ञायुधानि तत्र इष्टिः, तत्र एतानि अङ्गानि प्रयाजादीनि, अनन्तरं सन्निपत्योपकारकाणि बहूनि भवन्ति, ऋत्विजः भवन्ति। एवं तत्र ज्ञानं कर्मज्ञानम्। एतज्ज्ञानं भवति चेत् भेदज्ञानं किल? एतादृशभेदज्ञानं पुनः पुनः सम्पाद्यते चेत् द्वैतवासनायाः अभिवृद्धिः भवति। अते विरुद्धम् इत्युक्तम्। तर्हि तत्र उक्तं सिद्धान्तिना उद्गीतविचारः ब्रह्मविद्यायां वर्तते। नाम उपनिषत्शास्त्रे, वेदान्तशास्त्रे उद्गीतविचारः भवति। अनधिगतकर्मणः उद्गीतविचारः कथं भवितुमर्हति इति पृष्टं। तत्र वदति, कर्मशेषभूतः एव सः। सोमयागे उद्गीतः अङ्गम्, उद्गीतसम्बन्धी यद् उपासनं तदपि यागाङ्गम्। उपासने, ब्रह्मविषयके, मोक्षसाधने अस्य तु सम्बन्धः कोऽपि नास्ति। उद्गीत उपासनस्य सम्बन्धः नास्त्येव। तर्हि किमर्थं वेदान्तशास्त्रे उद्गीत उपासनम् आगतमिति चेत् ज्ञानरूपत्व अविशेषात् उद्गीत उपासनमपि ज्ञानस्वरूपं, ब्रह्मोपासनमपि ज्ञानस्वरूपम्। अतः उद्गीतसम्बन्धी उपासनम् अत्र उक्तमस्ति। स तु उद्गीतविचारः न साक्षात् सङ्गतः। साक्षात् सङ्गतः इत्यत्र सतु न तु इति पाठः अस्ति वा? तत्र सतु न तु इति पाठः कैश्चित् कृतः वर्तते। अथवा एवं कुर्मः, तत्र तुशब्दद्वयं वर्तते इति टीकायाम् उक्तम्। उद्गीतादिविचारस्तु इत्यत्र एकः तुशब्दः, सतु न साक्षात् सङ्गतः इति अपरः तुशब्दः। प्रथमतुशब्देन एका शङ्का व्यावर्त्यते, द्वितीयतुशब्देन अपरा शङ्का व्यावर्त्यते इति। तत्र प्रथमशङ्का का इति चेत्, उपनिषत्सु उद्गीत उपासनम् उक्तमस्ति। एवञ्च उपनिषत्सु अधीतत्वात् ब्रह्मविचारे उद्गीत उपासनमपि निरूप्यते। अग्रे तृतीयाध्याये उद्गीतविषये विचारः क्रियते।
तन्निर्धारानेव तद्दृष्टेः पृथग्यप्रतिबन्धः फलमिति सूत्रेण उद्गीत उपासनविषये उक्तमस्ति। बहुषु अधिकरणेषु उद्गीत उपासनं विचार्यते। एवञ्च ब्रह्मविचारे अस्मिन् शास्त्रे उद्गीत उपासनं निरूपयिष्यते। उपनिषत्सु उद्गीत उपासनम् उक्तम्। अतः उद्गीत उपासनं ब्रह्मविद्यापेक्षितम्। ब्रह्मविद्यया उद्गीत उपासनम् अपेक्षितम्। इदानीं पश्यतु, इदं वेदान्तशास्त्रम्, वेदान्तविचाररूपम्। एतत् विचारः कर्तव्यश्चेत् उद्गीत उपासनमपि विचारणीयम्। एतद् अन्तर्गततया तत्र तु उद्गीतज्ञानापेक्षा वर्तते। उद्गीतस्तावत् कर्माङ्गम्, कर्माङ्गत्वेन कर्मज्ञानमपि अपेक्षितमस्ति। यथा अङ्गिनः ज्ञानं विना अङ्गत्वज्ञानं न भवति। एवञ्च ब्रह्मविचारापेक्षितत्वम् उद्गीतविचारस्य अस्ति इति कर्मविचारापेक्षा ब्रह्मविचारस्य अस्ति इति काचित् शङ्का। तस्याः शङ्कायाः समाधानं तु शब्देन क्रियते। उद्गीतादिविचारस्तु कर्मशेषभूतः एव। कर्मशेषभूतः स विचारः। अत्र तु ज्ञानरूपत्व अविशेषात् अत्र आगतः। अनेन किम् उच्यते? इयं शङ्का व्यावर्तिता। उपनिषत्सु अधीतत्वेपि ब्रह्ममीमांसायां निरूपयिष्यमाणत्वेपि तस्य अपेक्षितत्वं तु नास्ति। अपेक्षितत्वं नास्ति इति अत्र उक्तमस्ति। कर्मशेषभूत एव इति कथनेन ब्रह्मज्ञानशेषभूतत्वं नास्ति इति सिद्धं किल? सिद्धं चेत् तदपेक्षा नास्ति। ब्रह्मविचारापेक्षितत्वम् उद्गीतोपासनस्य उद्गीतविचारस्य नास्ति इति अनेन वाक्येन उक्तम्। स तु न साक्षात् सङ्गतः इति द्वितीयवाक्येन द्वितीया शङ्का तत्र निरस्यते। स तु न साक्षात् सङ्गतः, इत्यनेन तत्र तत् अनधिगतकर्मणः न शक्यं कर्तुमिति चेत् इत्युक्तं किल, तस्य खण्डनं क्रियते। साक्षात् सङ्गतत्वं नास्ति। साक्षात् सङ्गतत्वं नास्ति इत्यनेन सङ्गतत्वशङ्का निराकृता। उद्गीतः तावत् अयमाशयः प्रथमवाक्येन कर्मशेषभूतत्वमेव अस्ति, ब्रह्मविचारशेषभूतत्वं नास्ति इति कृत्वा अस्य तावत् अपेक्षितत्वं नास्ति इत्युक्तम्। उद्गीतविचारस्य अपेक्षितत्वं नास्ति इत्युक्तम्। तत्र प्रथमवाक्येन। द्वितीयतु शब्देन किम् उक्तं? न साक्षात्, स तु न साक्षात् सङ्गतः इत्यनेन अस्तु नापेक्षितं भवतु, ब्रह्मविद्यया अनपेक्षितः भवतु उद्गीतविचारः, ब्रह्मविचारेण अनपेक्षितः भवतु उद्गीतविचारः, तथापि सङ्गतः किल, सङ्गतिः अस्ति किल, सङ्गतिः अस्ति चेत् तस्य ज्ञानम् अपेक्षितं किल इति पुनश्शङ्का। भोः साक्षात् सङ्गतिः नास्ति, तत् समाधानं ज्ञातं वा? अतः समुच्चित्य वदति यत्प्रधानं शास्त्रं तदपेक्षितमेव पूर्ववक्तुं किमपि वक्तव्यं। यत्प्रधानम् इत्यनेन साक्षात् सङ्गतत्वाभावः उच्यते। तदपेक्षितमेव इत्यनेन अपेक्षितत्वाभावः पूर्वोक्तः स्मर्यते। उद्गीतविचारे अपेक्षितत्वमपि नास्ति, साक्षात् सङ्गतत्वमपि नास्ति। अतः कर्मशेषभूत एव इत्यस्ति किल,
कर्म शेषभूत एव इत्यस्य अयमर्थः कर्मविचारशेषभूत एव इत्यर्थः। कर्मणः उद्गीतविचारः न शेषभूतः, शेषपरार्थत्वात्, शेषो नाम अङ्गम्, कर्मणः उद्गीतविचारः न शेषभूतः, ज्ञायते वा? कर्मणः उद्गीतशेषभूतः इति अद्वैतिना उक्तमस्ति। यत् प्रधानं शास्त्रं तदपेक्षितमेव किञ्चित् पूर्वोक्तं वक्तव्यम् इति। बाढं तत्र भास्करपक्षः अपि उच्यते। तदपेक्षितं च कर्मज्ञानमेव। सः वदति भास्करः ब्रह्म विचार अपेक्षितं कर्मविज्ञानमेव। कर्मविज्ञानं विना ब्रह्मविचारः न भवितुमर्हति। तदपेक्षितं च कर्मविज्ञानमेव। कर्मसमुच्चितात् ज्ञानात् अपवर्गश्रुते। भवतां कृते प्रथमतः एवं वदामि, भास्करपक्षः कश्चित्, यादवप्रकाशपक्षः अपरः, सिद्धान्तिपक्षः कश्चित्। भास्करपक्षे कर्मसमुच्चित ज्ञानेन मोक्षः उक्तः। समुच्चयस्तु अंगांगी कर्म अंगम ब्रह्मविद्या अंगी। कीदृशः अंगांगी भावः? प्रयाजादिवत् आराधोपकारकत्वम्। ज्ञातं वा? भास्करपक्षे समसमुच्चयः, कर्मणः वेदनस्य च विद्यायाश्च समसमुच्चयः। किं करोति कर्म? कर्म प्रतिबन्धनिवृत्तिं करोति, विद्या मोक्षं ददाति इति तेषां पक्षः। सिद्धान्तिपक्षः कः? कर्म समुचित ज्ञानेन ब्रह्म मोक्षः भवति इति सिद्धान्तिपक्षोऽपि, परन्तु सिद्धान्तिपक्षे समुच्चयः कीदृशः? अंगांगिभावेनैव, परन्तु तत्र अंगांगिभावस्तु सन्निपत्योपकारकत्वनिबन्धनः। एवं भेदः ज्ञातव्यः, तर्हि क्लेशः न भवति। अत एव मया ह्यः उक्तम् उत्पाद्य उत्पादक इति श्रुतप्रकाशिका पङ्क्तिः, तत्र सन्निपत्योपकारकत्वे एव साधुः भवति। एवं सिद्धान्ताः भिन्नतया ज्ञायन्ते चेत् अत्र उपरि ग्रन्थाः गच्छन्ति। बाढं तदपेक्षितं च कर्मविज्ञानमेव, तदपेक्षितं च कर्मविज्ञानमेव। किमपेक्षितं? ब्रह्मविचारापेक्षितं कर्मविज्ञानमेव। कर्मसमुचितात् ज्ञानात् अपवर्गश्रुतेः इति। प्राभाकरः भास्करपक्षे एतादृशपङ्क्तिरेव अस्ति इति वदन्ति। भास्करभाष्ये एतादृशपङ्क्तिः अस्ति। मया भास्करभाष्यं किञ्चित् पठितं, परन्तु इयं पङ्क्तिः मया न दृष्टा। भास्करभाष्ये एतादृशपङ्क्तिः अस्ति, कर्मसमुचितात् ज्ञानात् अपवर्गश्रुतेः। अपवर्गो नाम मोक्षः। वक्ष्यति च सर्वापेक्षा च यज्ञादिश्रुतेः अश्ववत्। अश्ववत् तत्र सर्वापेक्षा च यज्ञादिश्रुतेः अश्ववत् इति ब्रह्मसूत्रं वक्ष्यति। कः वक्ष्यति? सूत्रकारो वक्ष्यति। गृहस्थः यदा विद्यानुष्ठानं करोति तदा यज्ञादिकं तस्य अपेक्षितम्। अमेतं वेदानुवचनेन ब्राह्मणा विदिशन्ति यज्ञेन दानेन तपसा अनाशकेन। अनाशक इत्यस्य अनशनम् इत्यर्थः। सर्वापेक्षा च विद्या, गृहस्थस्य इयं विद्या सर्वापेक्षा आश्रमविहित कर्मानुष्ठान अपेक्षा। इदं सर्वं तु भाष्ये वर्तते, भगवता निश्चयेन कथितम्। अतः अस्माकं सिद्धान्ते कर्मत्यागः उक्तः इति परे निन्दन्ति। एते तु कर्माणि नानुतिष्ठन्ति, कर्मसु एतेषाम् आदरः नास्ति इति निन्दां कुर्वन्ति किल। सा निन्दा कथमागता इति चेत्
तस्याः निन्दायाः कारणभूतः वयम्। अस्माभिः सम्यक् कर्मानुष्ठानं न क्रियते, अतः अन्ये निन्दन्ति। भगवान् तु कर्मानुष्ठाने अत्यन्तम् आदरं वहति। अतः तद्रीत्या अस्माभिः इदं शास्त्रम् अध्येतव्यं। सर्वापेक्षा च कुतः यज्ञादिश्रुतेः। यज्ञादिश्रुतेः नाम यज्ञ तमेतं वेदावचनेन ब्राह्मणाः विदुषन्ति। तदर्थः इति चेत् यज्ञादिना तत्र तृतीया विभक्तिः वर्तते। यज्ञेन दानेन यज्ञादिनापि विदुषन्ति, वेदितुम् इच्छन्ति। वेदनसाधनानि यज्ञादि। अश्ववत् अश्वेन जिगमिषति इत्यत्र यथा अश्वस्य गमनसाधनत्वं तद्वत् इत्यर्थः। तद्वत् अत्रापि वेदनसाधनत्वम् उच्यते इति सूत्रार्थः। सः वदति तत्र यज्ञेन दानेन इत्युक्तं किल श्रुत्या कर्मसमुच्चितात् ज्ञानात् अपवर्गः श्रूयते वेदे। अपेक्षिते च कर्मणि अज्ञाते केन समुच्चयः केन नेति विभागः न शक्यते ज्ञातुम् इति। तत्र अपेक्षिते च कर्मणि अज्ञाते केन नित्यनैमित्ते कर्मणा समुच्चयः, काम्यनिषिद्धकर्मणा न समुच्चयः इति अस्माभिः तत्र कश्चित् विभागः ज्ञातव्यः वर्तते किल। अपेक्षिते च कर्मणि अज्ञाते केन समुच्चयः केन न इति विभागः न ज्ञायते। टीकायाम् उक्तं वर्तते यज्ञेन दानेन तपसा नाशकेन ब्राह्मणा विदुषन्ति इति। तत्र विद्याविषये उक्तमस्ति। तत्र पदार्थविधया कर्माणि उक्तानि, वाक्यार्थज्ञाने पदार्थज्ञानं कारणम्। एवञ्च ब्रह्मविद्याबोधकम् इदं वाक्यं यदि अस्माभिः अवगन्तव्यम्, एतादृशवाक्यार्थज्ञानम् अस्माभिः यदि प्राप्तव्यं तर्हि पदार्थज्ञानम् अपेक्षितं किल इत्यर्थः। केचित् बाढमिति वाक्यं सिद्धान्तिनः चोद्यम् इति वदन्ति। चोद्यं नाम प्रश्नम् इति वदन्ति। तस्मिन्नपि पक्षे एवमेव अर्थवर्णनं कर्तव्यम्। यतः वयमपि इदं स्वीकुर्मः किल, परन्तु टीकाकारैः इदम् उक्तमस्ति बाढमित्यादेः सिद्धान्तिचोद्यपरत्वादपि भास्करमतपरत्वम् उचितम्। कर्मसमुच्चितात् ज्ञानात् अपवर्गश्रुतेः इत्यस्ति ग्रन्थस्य भास्करीयभाष्ये श्रूयमाणत्वात्। अतः भास्करपक्षः अयम् इति कथनमेव युज्यते। आचार्यैरपि तथैव बोधिताः वयम्। अतः तदेव पूर्ववृत्तम्। तदेव नाम कर्मविचारः एव पूर्ववृत्तः, कर्मज्ञानमेव पूर्ववृत्तः। नैतद्युक्तम् अद्वैती वदति सकलविशेषप्रत्यनेकचिन्मात्र ब्रह्मविज्ञानादेव अविद्यानिवृत्तेः। सकलविशेषप्रत्यनेकचिन्मात्र ब्रह्मविज्ञानादेव अविद्यानिवृत्तेः। विद्यानिवृत्तिः चिन्मात्र ब्रह्मज्ञानेन भवति। तत्र कर्मणः कः सम्बन्धः? सकल विशेष प्रत्यनेक, विशेषो नाम भेदः, सजातीय विजातीय स्वगत भेदः। मया परिभाषाया व्याख्याने उक्तमस्ति। कश्चित् श्लोकः तेषां वर्तते। वृक्षः वर्तते, वृक्षस्य अन्यवृक्षेभ्यः यो भेदः सः सजातीयभेदः। वृक्षस्य घटपटादिभ्यो यो भेदः सः विजातीयभेदः। वृक्षस्य स्वगतशाखादिभ्यो यो भेदः सः स्वगतभेदः। विजातीयभेदः सजातीयभेदः। घटपटादिभ्यो भेदः विजातीयभेदः।
स्वगतभेदो नाम अत्र तु स्वगतः भेदः स्वगतभेदः स्वगतो भेदः इति वा अतः स्वगतेभ्यो भेदः इत्यपि वक्तुं शक्यते। नाम भेदशब्दः विशेषपरतया तैः व्याख्यातः प्राचीनैः अद्वैतिभिः। तर्हि शाखादिरेव विशेषः इति वक्तुं शक्यते, अथवा शाखादिभ्यो यो भेदः सोऽपि वक्तुं शक्यते। यदि पृथक् अन्यपदार्थः स्यात् तर्हि अयं भेदो भवति। तत्र तात्पर्ये तु तत्र किमपि वैलक्षण्यं नास्ति। यदि द्वितीयपदार्थः भवति तदानीमेव तद्भेदो भविष्यति। द्वितीयपदार्थः भेदशब्देन वक्तुं शक्यते, तत्प्रतियोगिकभेदोऽपि भेदशब्देन वक्तुं शक्यते। अस्तु, तदेव वदति सकलविशेषप्रत्यनीकनाम तादृशभेदरहित चिन्मात्र ब्रह्मविज्ञानादेव अविद्यानिवृत्तेः। अविद्या तावत् अज्ञानं मिथ्याभूतस्य पदार्थस्य कर्मोपयोगः नास्ति। मिथ्याभूतस्य पदार्थस्य निवृत्तौ कर्मणः उपयोगः नास्ति। इदानीं पश्यामः, रज्जुसर्पज्ञानं वर्तते, रज्जौ सर्पज्ञानं वर्तते। अयं मिथ्याभूतसर्पः कर्मणा दण्डादिप्रहारेण न गच्छति, नायं सर्पः इति ज्ञानमात्रेण गच्छति किल। अविद्यानिवृत्तिरेव हि मोक्षः। वर्णाश्रमविशेष साध्य साधन इति कर्तव्यतादि अनन्तविकल्पास्पदं कर्म सकलभेददर्शननिवृत्तिरूप अज्ञाननिवृत्तेः कथमिव साधनं भवेत्। पश्यन्तु, वर्णाः चत्वारः वा, आश्रमाः चत्वारः, तत्र वर्णाश्रमविशेषाः चत्वारः। इदं साध्यम्, इदं साधनम् इति कर्तव्यता नाम किं भवति? कर्ण अनुग्राहकत्वम् इति कर्तव्यतात्वम् इति लक्षणं कथितमस्ति। कर्तव्यस्य प्रकारः इति कर्तव्यता प्रकारविशेषः इति इत्यादि अनन्तविकल्प आस्पदं। विकल्पो नाम विविधकल्पः, भेदः, भेद आस्पदं नाम भेदास्पदं नाम भेदविशिष्टं कर्म सकलभेददर्शननिवृत्तिरूप अज्ञाननिवृत्तेः। तत्र सकलभेददर्शननिवृत्तिरूपा अज्ञाननिवृत्तिः इत्यस्ति। अज्ञानं नाम अविद्या, मूलाविद्यायां सकलभेददर्शनमपि अन्तर्गतम्। अतः सकलभेददर्शननिवृत्तिः अज्ञाननिवृत्तिः इति कथनं न अयुक्तं वर्तते। सकलभेददर्शननिवृत्तिरूपा या अज्ञाननिवृत्तिः इति कथने दोषः नास्ति। अज्ञाननिवृत्तौ इदमपि अन्तर्गतं किल, इयमपि सकलभेददर्शननिवृत्तिरपि अन्तर्गता वर्तते। कथमिव साधनं भवेत् इति, कथमिव न कथञ्चिदपि। इव शब्दः अलीकार्थकः। अस्माभिः पूर्वमेव उक्तमस्ति, इदं द्वैतवासनाजनकं कर्म। द्वैतवासनायां परिपुष्टायां कदापि तत्र अविद्यानिवृत्तिः न भवति, अविद्यायाः पोषणमेव भवति इति तेषाम् आशयः। श्रुतयश्च कर्मणाम् अनित्यफलत्वेन मोक्षविरोधित्वं ज्ञानस्यैव मोक्षसाधनत्वं दर्शयन्ति अन्तवदेवास्य भवति। तद्यथेः कर्मचितो लोकः क्षीयते, एवमेव अमुत्र पुण्यचितो लोकः क्षीयते। ब्रह्मविदाप्नोति परं ब्रह्मवेद ब्रह्मैव भवति, तमेवं विदित्वा अतिमृत्युमेति। अत्र अन्येषां वाक्यानाम् अर्थवर्णनं पूर्वमेव कृतं। ब्रह्मवेद ब्रह्मैव भवति, तत्र ब्रह्मवेद ब्रह्मैव भवति इत्यनेन यः प्राप्त यद् प्राप्यं उभयोः अभेदः उच्यते। ब्रह्मैव इति एवकारेण ब्रह्मभेदनिवृत्तिः क्रियते। ब्रह्मवेद ब्रह्मैव भवति, तमेव विदित्वा अतिमृत्युमेति, तं विदित्वैव मृत्युम् अत्येति। तं विदित्वैव मृत्युम् अत्येति। ज्ञातं वा? तत्र विदित्वैव इति एवकारेण कर्मणो निषेधः क्रियते। ज्ञानेनैव मोक्षः।
ज्ञानेनैव मोक्षः इति तावत् अस्माकं सिद्धान्ते भगवतः सिद्धान्ते तु विरुद्धं नास्ति। अस्माभिस्तु तस्य अर्थवर्णनं यथाश्रुतमेव अस्माभिरपि स्वीक्रियते। तत्र एवमुच्यते किल, प्रपन्नादन्येषां न दिशति मुकुन्दो निजपदम्, प्रपन्नादन्येषां न दिशति मुकुन्दो निजपदम् इत्यस्ति। प्रपन्नादन्येषां मुकुन्दः निजपदं न दिशति इत्युक्तौ तर्हि उपासनं ये कुर्वन्ति तेषां मोक्षः नास्ति वा? इदं सम्पूर्णं भगवता रचितं शास्त्रम् उपासनस्य मोक्षप्रदत्वप्रतिपादकमेव शास्त्रम्। तर्हि वेदान्तदेशिकैः एवं लिखितं प्रपन्नादन्येषां न दिशति मुकुन्दो निजपदम् इत्युक्तौ। तत्र तु भक्तौ उपासनेपि प्रपत्तिरन्तर्गता, प्रपत्तौ अपि भक्तिरन्तर्गता। प्रपन्नास्तावत् प्रपत्त्यनन्तरं भक्तिं भगवत्प्रीतिरूपम् अनुतिष्ठन्ति, भक्तास्तावत् प्रपत्तिम् अनुतिष्ठन्ति उपासननिष्पत्त्यर्थम्। अतः तेपि प्रपन्ना एव। तद्वत् ज्ञानादेव मोक्षः इति कथनम् अस्माकं सिद्धान्ते विरुद्धं नास्ति, सिद्धान्ते वक्ष्यते। अत्र तमे विदित्वा इत्यत्र एवमेव अर्थवर्णनं टीकायां कृतं। नान्यः पन्थाः अयनाय विद्यते इति अनन्तरवाक्यमस्ति, श्वेताश्वतरोपनिषद्वाक्यमिदं। नान्यः पन्थाय विद्यते इति अनन्तरवाक्यमस्ति, तत् दृढीकरोति इति एतैः व्याख्यानं श्रुतप्रकाशकाय। यदपि च इदमुक्तं यज्ञादिकर्मापेक्षा विद्या इति भास्करैः उक्तं किल, तत्र उच्यते तद्वस्तुविरोधा शुद्ध्यक्षरपर्यालोचनया च अन्तःकरणनैर्मल्यद्वारेण विविदिषोत्पत्तौ वियुज्यते न फलोत्पत्तौ विविदिषन्तीति श्रवणात्। तत् वस्तुविरोधादिति अस्ति। तत् नाम यदुक्तं तत् अयुक्तम् इति किल वक्तव्यं, परन्तु अयुक्तम् इति उपरि पङ्क्तिर्नास्ति। अतः तत् इत्यनेन तत् कर्म वस्तुविरोधात् श्रुत्यक्षरपर्यालोचनया इति। वस्तुविरोधो नाम अर्थस्वभावे विरोधः, द्वैतवासनाजनकत्वम् अनित्यफलकत्वम् च। ब्रह्मज्ञानं नित्यफलकम्, द्वैतवासनाजनकं न। कर्म द्वैतवासनाजनकम्, अनित्यफलकम्। इदमेव वस्तुविरोधशब्देन अत्र विवक्षितम्। अनन्तरं शुद्धक्षरपर्यालोचनया च, शुद्धक्षरपर्यालोचना विविदिशन्ति यज्ञेन इत्युक्तम्। यज्ञेन विदन्ति इति नोक्तम्, यज्ञेन विविदिशन्ति इत्युक्तम्। शुद्धक्षरपर्यालोचना इति क्रियते तर्हि विविदिषां प्रत्येव यज्ञादीनां साधनत्वं लभ्यते, विद्यां प्रति साधनत्वं तु न लभ्यते, शुद्धक्षरपर्यालोचना। तर्हि विविदिषां प्रति यज्ञादीनां कथं कारणत्वम् इति चेत् अन्तःकरणनैर्मल्यद्वारेण कश्चित् जनः बहुकालं वेदोक्तनित्यकर्मानुष्ठानं नित्यनैमित्तिकर्मानुष्ठानं करोति चेत् अन्तःकरणनैर्मल्यं भवति। निर्मले सति मनसि तस्य विविदिषा जायते। विविदिषा जायते चेत् विविदिषायां जातायां समाधीनामेव अन्तरंग उपायतां श्रुतिरेवाह इति तत्र वदति समाधीनामेव अंगत्व अंतरंगोपायत्वम् अस्ति। शान्तोदान्तः उपरतस्थितिक्षु समाहितो भूत्वा आत्मन्येव आत्मानं पश्येत् इति श्रुतिः। शान्तः मया पूर्वमेव उक्तमस्ति, शान्तो नाम अन्तरिन्द्रियनिग्रहवान्, दान्तः बहिरिन्द्रियनिग्रहवान्, उपरतः इत्यस्य सर्वकार्येषु तत्र
सर्वकार्येभ्यः अयं विरतः उपरतः तितिक्षुः तितिक्षुः इत्यस्य अर्थवर्णनं कृतमस्ति। तितिक्षुः नाम सः सहिष्णुः इत्यर्थः। तितिक्षुः इत्यस्य सहिष्णुः इत्यर्थः तथैव मया स्मर्यते। समाहितः नाम समाधिमान् भवति। अत्र चित्तं तावत् किं भवति तरङ्गरहितं भवति इत्यर्थः। भूत्वा आत्मन्येव आत्मानं पश्ये आत्मना आत्मन्येव पश्ये। अत्र आत्मना मनसा इत्यर्थः। मनसा आत्मनि पश्ये आत्मनि तत्र जानीयात् इत्यर्थः। आत्मनि एकत्वं जानीयात् आत्मनि तत्र अभेदं जानीयात् इत्यर्थः। अत्र समाधीनामेव इत्युक्तं किल। समाधीनामेव इति एवकारः वर्तते। श्रुतिरेव आह इति अस्ति। तत्र कर्मणः समुच्चयपक्षो वा विकल्पपक्षो वा न स्वीकार्यः। विविधशाय ज्ञानोत्पत्तौ समाधीनामेव अन्तरङ्गोपायतां श्रुतिरेव आह। समाधिभिः सह समुच्चयेन विकल्पेन च इति कर्तव्यतात्वं कर्मणां भवति वा इति शङ्का। तत्र प्रथमशङ्कायाः निरासः क्रियते। विदिशायां जातायां ज्ञानोत्पत्तौ समाधीनामेव इति एवकारेण समुच्चयः वार्यते। तर्हि विकल्पः भवतु इति चेत् विकल्पोऽपि वक्तुं न शक्यते। समाधीनाम् इन्द्रियव्यापार उपरतिरूपत्वं यज्ञादिकर्मणः तत्प्रवृत्तिरूपत्वम् एवञ्च अन्योन्यविरोधित्वात् समुच्चयः न भवति। अन्योन्यविरोधित्वात् समुच्चयः न भवति इति समाधीनामेव इत्यनेन कथितं वर्तते। आत्मन्येव आत्मानं पश्येत् इत्यत्र आत्मना इति मया उक्तम्। आत्मना इति पङ्क्ति नास्ति। आत्मन्येव आत्मानं पश्येत् नाम आत्मदर्शनम् अत्र विधीयते उच्यते। आत्मन्येव इत्यनेन आत्मनि इति शब्दस्य अर्थः अस्माभिः चिन्तनीयः। अथवा आत्मन्येव आत्मानं पश्येत् मनसि आत्मानं पश्येत् इति अर्थवर्णनं तु वक्तुं न शक्यते। तेषां ग्रन्थः द्रष्टव्यः। अत्र आत्मनि इत्यस्य व्याख्यानं तु नास्ति। अस्तु, एतावता किम् आयातम्? एवकारद्वयेन समुच्चयः विकल्पश्च तत्र विदस्यते इत्युक्तं किल। एकः एवकारः समुच्चयम् अपरः एवकारः विकल्पं विदस्यति इति अर्थो नास्ति। एवकारद्वयेनापि मिलित्वा समुच्चयपक्षः विकल्पपक्षश्च व्यावर्त्यते। समुच्चयपक्षस्तु व्यावर्त्यते तत्र विरोधात्। विकल्पपक्षोऽपि व्यावर्त्यते तेनैव कारणेन तुल्यबलत्वाभावादपि। तुल्यबलयोर्हि विकल्पः। समाधीनाम् आत्मदर्शनं प्रति साक्षात् साधनत्वं, शीघ्रं प्रतिपन्नं च तत् साक्षात् साधनत्वं। न्यायनिरपेक्षतया श्रुत्या साक्षात् प्रतिपन्नं तत् श्रुतिरेव आह साक्षात् प्रतिपन्नं तत्। कर्मणां तादृशसाधनत्वं न्यायसापेक्षं वक्तव्यम् इति अभिप्रायः। तदेवं जन्मान्तरशतानुष्ठित अनभिसंहित फलविशेष कर्ममुदित कषायस्य विविदिशोत्पत्तौ सत्यां सदैव सौम्येदमग्रासीदेकमेवाद्वितीयं सत्यं ज्ञानमनन्तं ब्रह्म निष्कलं निष्क्रियं शान्तं निरवध्यं निरजनं
अयमात्मा ब्रह्म तत्त्वमसि इत्यादि वाक्यजन्यज्ञानात् अविद्या निवर्तते अयमस्ति। तत्र जन्मान्तरशतेन अनुष्ठितम् अनभिसंहितफलविशेषं कर्म। अनभिसंहितफलविशेषं नाम फलाभिसन्धानं विहाय तत्र बहुकालम् अनेन कर्मानुष्ठानं कृतं। तेन कषायमर्दनं जातं। कषायो नाम पापं, पापनाशो जातः। अनन्तरं विविदिषा जाता। विविदिषा जाता चेत् तदानीं वेदान्तवाक्यानि सन्ति किल, सदैव सौम्यतमग्रासीत् एकमेवाद्वितीयं। तत्र अयम् अर्थः तत्र उक्तः वर्तते। अद्वितीयम् एकम् इत्यस्ति, सदैव इत्यस्ति। तत्र भेदत्रयं विधस्यते। सजातीय विजातीय स्वगत भेद निवृत्तिः पदत्रयेण क्रियते इति तेषाम् अभिप्रायः। तत्र सजातीय भेदः विजातीय भेदः स्वगत भेदश्च भवन्ति। अद्वितीयम् इत्यनेन तत्र विजातीय भेदः निषिध्यते इति वक्तव्यं, परन्तु अत्र तेषां निर्भरः नास्ति। सदैव इति एवकारेण एको भेदः निरस्यते। एवमेव अन्यपदद्वयेन भेदनिरसनं कर्तव्यम्। सत्यं ज्ञानम् अनन्तं ब्रह्म इति वाक्यमस्ति। अनेन वाक्येन आनृत जड परिच्छिन्न भिन्नं ब्रह्म लभ्यते। सत्यम् इत्यनेन अनृतभिन्नं, ज्ञानम् इत्यनेन जडभिन्नम्, अनन्तम् इत्यनेन परिच्छिन्नभिन्नं ब्रह्म लभ्यते। यतः ब्रह्म निर्विशेषं, सत्यत्वविशिष्टं ज्ञानत्वविशिष्टम् अनेन वाक्येन बोध्यते इति वक्तुं न शक्यते। कुतः? ब्रह्मणः निर्विशेषत्वात्। अतः किं वक्तव्यम्? अभावरूपत्वं वक्तव्यम्। अभावस्य तावत् अधिकत्वं नास्ति किल। अभावः व्यावृत्तिरूपः, व्यावृत्तिरूपः अभावः अत्र उच्यते। निष्कलं नाम कलारहितम् अवयवरहितं, निष्क्रियं क्रियारहितं, शान्तं ऊर्मिषट्करहितं। तथा अशनायाभिभासे जरामृत्यु शोकमोहौ इति ऊर्मिषट्कम् इत्युच्यते। ऊर्मिषट्करहितम् अयमात्मा ब्रह्म इति अयमात्मा ब्रह्म नाम इदम् ऐक्यप्रतिपादकं वाक्यं। तत्त्वमसि ऐक्यप्रतिपादकं वाक्यं, महावाक्यम् इत्यपि उच्यते। अयमात्मा ब्रह्म तत्त्वमसि इत्यादि वाक्यजन्यज्ञानात् अविद्या निवर्तते। कस्य? विविदिषायां जातायां समाधि सम्पन्नस्य पुरुषस्य किं भवति? एतद्वाक्यजन्यं यद् ज्ञानं भवति तद् ज्ञानम् अविद्यां निवर्तयति। वाक्यार्थज्ञान उपयोगीनि च श्रवणमननं निधिध्यासनानि। वाक्यार्थज्ञानं जायते। वाक्यार्थज्ञानं कथं जायते चेत् श्रवण मनन निधिध्यासनैः जायते। श्रवणं नाम वेदान्तवाक्यानि आत्मैकत्वविद्याप्रतिपादकानि इति तत्त्वदर्शिनः आचार्यात् न्याययुक्तार्थग्रहणं। पश्यतु, एतानि विशेषणानि सन्ति। वेदान्तवाक्यानि आत्मैकत्वविद्याप्रतिपादकानि, आत्मैकत्वप्रतिपादकानि इत्यनुक्त्वा आत्मैकत्वविद्याप्रतिपादकानि इति अत्रापि उक्तम्। आत्मैकत्वज्ञानप्रतिपादकान्येव वेदान्तवाक्यानि इति तत्त्वदर्शिनः आचार्य, तत्त्वदर्शी यः आचार्यः तस्मात् न्याययुक्तार्थग्रहणं। न्याययुक्तस्य अर्थस्य सामान्यतः सा वदति तत्त्वमसि इति वाक्यमस्ति, तस्य ऐक्यम् अर्थः इति उच्यते चेत् श्रुत्वा नागन्तव्यम्। उपक्रमोपसंहारादिभिः षड्विधतात्पर्यलिङ्गैः इदं वाक्यम् ऐक्यपरम् इति सः प्रतिपादयति चेदेव श्रोतव्यम्। तथा श्रूयते चेदेव श्रवणम्। तत्र आत्मैकत्वविद्याप्रतिपादकानि इत्यस्य
आत्मैकत्वविज्ञानस्य प्रतिपादकानि इति एकः अर्थः, अथवा आत्मैकत्वविद्यानिष्पादकानि इति अर्थः टीकायाम् उक्तः वर्तते। तत्र ज्ञानानुकूलव्यापारः तत्र प्रतिपत्तिशब्देन प्रतिपादनशब्देन लभ्यते चेत् तत्र तदन्तर्गत ज्ञानप्रतिपादकम् अन्यत् पदमस्ति चेत् अनुकूलव्यापारमात्रं प्रतिपादकशब्दस्य अर्थः विशिष्टवाचकानाम् इति न्यायेन। एवम् आचार्योपदिष्टस्य अर्थस्य स्वात्मनि एवमेव युक्तमिति हेतुतः प्रतिष्ठापनम् आचार्येण अर्थः उक्तः। सः अर्थः एवमेव युक्तमिति स्वात्मनि हेतुतः प्रतिष्ठापनम्, स्वात्मनि नाम स्वमनसि इत्यर्थः, मनसि प्रतिष्ठापनं कर्तव्यम्। इदं युक्तमेव, युक्तिभिः अनुचिन्तनं मनम्। एतद्विरोधि अनादिभेदवासना निरसनाय अस्त्यैव अर्थस्य अनवरतभावना निधिध्यासनम्। अयं किं करोति? श्रवणं कृतवान्, मननं कृतवान्, मननानन्तरं तेन किञ्चित् कार्यं कर्तव्यम्। अनादिभेदवासना निरसनं कर्तव्यम्। मननं कृतं तावत् उपपत्तिर्नास्ति, भेदवासना इति पुष्कला भवति, तर्हि किं कर्तुं शक्यते? एतद्विरोधि नाम आत्मैकत्वविद्या विरोधि, आत्मैकत्वज्ञान विरोधि अनादिभेदवासना वर्तते। अनादिभेदवासना निरसनार्थम् अनेन अनवरतभावना कर्तव्या, चिन्तनं कर्तव्यं। तदेव चिन्तनं निधिध्यासनं भवति। तर्हि श्रवण मनन निधिध्यासनैः निरस्तभेदवासनः अयं पुरुषो जातः। तदानीम् इदं वाक्यार्थज्ञानमस्ति किल, तद् अविद्यां निवर्तयति। एवं रूपस्य श्रवणस्य अवश्यापेक्षितमेव पूर्ववृत्तं वक्तव्यम्। एतादृशं यत् श्रवणं तस्य अवश्यापेक्षितं यदस्ति तदेव पूर्ववृत्तं वक्तव्यम्। अस्माभिः पूर्वमेव उक्तं कर्मणः पूर्ववृत्तत्व, कर्म विचारस्य पूर्ववृत्तत्वं नास्त्येव, अत्यन्तं विरुद्धम् इत्युक्तं। तर्हि किं तत् पूर्ववृत्तं चेत् नित्यानित्यवस्तुविवेकः, शमदमादिसाधनसम्पत्, इहामुत्रफलभोगविरागः, मुमुक्षुत्वं च इति एतत् साधनचतुष्टयं। ज्ञातं वा? नित्यानित्यवस्तुविवेकः इति शब्दार्थवर्णनम् अत्र अस्माकम् अनावश्यकम्। यदा भवन्तः जानन्ति एव अयं नित्यः अयम् अनित्यः इति यः विवेकः, तत्र स्वारस्यमस्ति। एतत् साधनचतुष्टयम् अनेन विना जिज्ञासा अनुपत्तेः। एतत् साधनचतुष्टयेन विना जिज्ञासा न भवति, ब्रह्मविचारः न भवति। कुतः? अर्थस्वभावादेव इदमेव पूर्ववृत्तमिति ज्ञायते। अत्रापि एवकारद्वयम्। कः अर्थस्वभावः चेत् नित्यानित्यवस्तुविवेकः भवति चेत् इह अमुत्र फलभोगविरागः भवति। पश्यन्तु, इदं नित्यम् इदम् अनित्यम् इति विवेकः भवति चेत् तत्र सांसारिकफले इच्छा न भवति, तत्र मुमुक्षुत्वं च भवति। नित्यानित्यवस्तुविवेकेन इहामुत्रफलभोगविरागः मुमुक्षुत्वं च भवति। शमदवादिसाधनसम्पत् पृथक् भवति कारणम्। शमदवादिसाधनसम्पत् किं करोति? मनोवधानं प्रति कारणं वर्तते। शमादिकम् अस्ति चेदेव मनसः अवधानं भवति। अत्र किञ्चित् सूक्ष्मं वर्तते, वदामि। शमादीनामेव अन्तरङ्गोपायतां श्रुतिरेव आह इत्युक्तं किल, ते शमादयः अन्ये। शमदमादिसाधनसम्पत् इत्युक्ता सम्पत् अन्या। इयं सम्पत् ब्रह्मविचारार्थ, शमदमादिः तावत् ब्रह्मज्ञानार्थ।
शमदमादिस्तावत् ब्रह्मज्ञानार्थः तज्ज्ञानम् अन्यत् तज्ज्ञानं मोक्षसाधकं ज्ञानं किल अत्र तु विचारार्थं शमदमादिसाधनसम्पत् अपेक्षिता शमदमादिसाधनसम्पत् यदि नास्ति शमदमादिसाधनसम्पत् यदि न भवति तर्हि किमायाति शमदमादिसाधनसम्पदः अभावे पुरुषस्य मनोवधानं नास्ति इति अर्थः मनोवधानं नास्ति ब्रह्मविचारः कथं भवितुमर्हति किञ्चित् एकाग्रचित्तता अपेक्षिता किल तदेव वदति अत्र अयमेव अर्थस्वभावः अर्थस्वभावादेव इदमेव इति एवकारेण अन्यस्य पूर्ववर्तित्वं नास्ति इति ज्ञायते इदमेव इत्यनेन अन्यस्य पूर्ववर्तित्वनिषेधः अर्थस्वभावादेव इत्यनेन अर्थस्वभावादेव इति एवकारेण अर्थस्वभावभिन्नेन निर्णयः न कर्तव्यः इति विरुद्धस्य कर्मविचारस्य पूर्ववृत्तत्वं न वक्तव्यमित्यर्थः तत्र अर्थस्वभावो नास्ति अर्थस्वभावस्य विरुद्धः पदार्थः विरोधः इति पदार्थः अर्थविरोधः इति पदार्थः अर्थस्वभावः अर्थविरोधः यदुक्तं भवति इति अत्र अर्थस्वभाव इत्यस्य व्याख्यानं कृतं टीकायां ज्ञानार्थस्वभावः कर्मार्थस्वभावः समाद्यर्थस्वभावश्च अत्र अर्थस्वभावपदेन स्वीकार्यः अयम् आशयः ज्ञानस्य कः स्वभावः निरपेक्ष उपायत्वस्वभावः कर्मणः कः स्वभावः वेदावलिम्बित्वेन विरुद्धस्वभावः समादेः निवृत्तिरूपत्वेन प्रवृत्तिरूपकर्म विरोधित्वस्वभावः समाद्यर्थस्वभावः ज्ञानार्थस्वभावः कर्मार्थस्वभावः कर्मणः अर्थस्वभावः एतत् तृतीयमपि अत्र स्वीकर्तव्यमिति टीकाकारेण उक्तमस्ति अत्र यदुक्तं भवति इति अस्ति यदुक्तं भवति इत्यनेन किम् उच्यते नाम पूर्वोक्तमपि किञ्चित् उच्यते किञ्चित् उपाद्यते संक्षिप्तस्य विस्तारः विस्तृतस्य संक्षेपः तत्र यत्र तावत् संशयः वर्तते तस्य निराकरणम् एतत् तृतीयम् एतदुक्तं भवति इत्यनेन क्रियते अपेक्षितस्य विस्तारः एतदुक्तं भवति न इति कश्चित् श्लोकः वर्तते तत्त्वटीकायां तस्य अर्थः मया उक्तः तत्त्वटीकायां वर्तते अत्रैव वर्तते एतदुक्तं भवति तत्र तैः उक्तमस्ति ब्रह्मस्वरूप आच्छादक अविद्यामूलम् अपारमार्थिकं भेददर्शनमेव बन्धमूलम् सिद्धान्तं स्फुटीकरोति ब्रह्मस्वरूप आच्छादिका अविद्या अविद्यायाः कार्यद्वयम् आच्छादनम् एकं कार्यं द्वितीयं कार्यं प्रवर्तनं पूर्वं मया नोक्तम् इति मन्ये परिभाषायाम् उक्तं ब्रह्मस्वरूपम् अविद्यात् साधयति साधनं कृत्वा अनन्तरं प्रवर्तयति विवर्तः भवति भेददर्शनं कदा भेददर्शनं कस्य भवति ब्रह्मणः भवति ब्रह्मणः भेददर्शनं कदा भवति ब्रह्मस्वप्रकाशं यदि भवति स्वस्मिन् भेददर्शनं ब्रह्मणः कथं भवितुमर्हति स्वरूपे आच्छादिते एव भवति तदेव तिरोधानम् आच्छादनम्
अनन्तरं तत्र प्रवृत्तिः तदेव उच्यते अविद्यायाः शक्तिद्वयम् आवरणशक्तिः विक्षेपकशक्तिः इति। आवरणशक्त्या तत्र आवृतं भवति ब्रह्मस्वरूपम्, अनन्तरं विक्षेपशक्त्या विवर्तो भवति, जगत् सृष्टिः भवति। सृष्टिः नाम वस्तुतः सृष्टिः नास्ति, खलु भ्रान्तिः। तादृश आच्छादक अविद्यामूलं तत्र अविद्यया आच्छादक अविद्यामूलमिति तु सार्थकपदप्रयोगः। सार्थकपदप्रयोगः आच्छादकत्वादेव आच्छादकत्वविशिष्ट अविद्यया भेददर्शनं जातम् अपारमार्थ्यम्। भेददर्शनं बन्धस्य मूलम्। आच्छादक अविद्यामूलम् इत्यत्र बहुव्रीहिसमासः, बन्धमूलम् इत्यत्र तत्पुरुषसमासः। बन्धस्य मूलं भेददर्शनम्। बन्धः अपारमार्थिकः, स च समूलः अपारमार्थिकत्वादेव ज्ञानेनैव निवर्त्यते। तत्र ज्ञानं भवति किल, ज्ञानस्य निवृत्ति ज्ञानं भवति किल। ज्ञानं तु ज्ञानस्य निवृत्तिकरत्वम् इष्टम्। ज्ञानं हि अपारमार्थिकपदार्थं नाशयति। अपारमार्थिकपदार्थस्य निवृत्त्यर्थं दण्डादिकं नापेक्षितम्। निवर्तकञ्च ज्ञानं तत्त्वस्यादि वाक्यजन्यम्। तस्य एतस्य वाक्यजन्यस्य ज्ञानस्य स्वरूपोत्पत्तौ कार्ये वा कर्मणोपयोगः। पश्यतु, पूर्वोक्तवाक्यद्वयं पूर्वम् अनुक्तम्। आच्छादक अविद्या इत्यादिकं तु पूर्वं नोक्तं, तदत्र उक्तम्। यदुक्तं भवति तस्य कार्यं पूर्वोक्तमेव इदानीं सम्यक् उपपादयति। वाक्यजन्यज्ञाने स्वरूपोत्पत्तौ कार्ये वा कर्मणः नोपयोगः। ज्ञानस्य उत्पत्तौ वा ज्ञानस्य कार्ये वा कर्मणः न उपयोगः। विविदिषायामेव तु कर्मणः उपयोगः। विविदिषायामेव कर्मणः, विविदिषा एव कार्येण ततः परं कर्मणां सम्बन्धः नास्ति। स च पापमूल रजस्तमो निवर्हणद्वारेण पापस्य मूलभूतं रजः तमश्च तस्य निवर्हणं यदि क्रियते तर्हि सत्त्वस्य विवृद्धिर्भवति। रजस्तमसोः निवर्हणं यदि क्रियते सत्त्वस्य विवृद्धिः भवति इति इमम् उपयोगम् अभिप्रेत्य ब्राह्मणा विविदिशन्ति इत्युक्तम्। ज्ञायते वा? ब्राह्मणा विविदिशन्ति इति वाक्यं विविदिषायां यज्ञादीनां साधनत्वं वदति। कथं साधनत्वं? पापनिवर्हणद्वारा सत्त्वविवृद्धिः सम्भवति। सत्त्वे विवृद्धे सति विविदिषा जायते इत्यभिप्रायेण इदं वेदवाक्यं प्रवृत्तम्। अतः कर्मज्ञानस्य अनुपयोगात् उक्तमेव साधनचतुष्टयं पूर्ववृत्तमिति वक्तव्यम्। विरोधात् अप्रमाणत्वात् चित्तशुद्ध्युपयोजनात् ज्ञानमात्रस्य हेतुत्व श्रुतेः सामर्थ्यतोऽपि च समाद्यङ्गकताम्नानात् नधीकर्म समुच्चयः श्रवणादिक्रमो निद्र वाक्यजाधिर्विमोचिका इति तत्र श्लोकद्वयम् उक्तमस्ति। सङ्ग्रहः विरोधात् कर्मणाम् अनित्यफलकत्वं भेदवासनाजनकत्वं च वर्तते। विरोधः अप्रमाणत्वात् इत्यनेन तत्र किं भवति? कर्मणां वेदनसाधनत्वे किमपि प्रमाणं नास्ति। विद्यासाधनत्वे प्रमाणं नास्ति। श्रुत्यक्षरपर्यालोचनया इति प्रमाणं नास्ति। चित्तशुद्धि उपयोजना कर्मणां वैफल्यं नास्ति, चित्तशुद्ध उपयोगः वर्तते। अपि च ज्ञानमात्रस्य हेतुत्वश्रुतिरस्ति। तमेव विदित्वा अतिमत्वमेति इति ज्ञानमात्रस्य हेतुत्वश्रुतिः अस्ति। सामर्थ्यतोऽपि च तत्र ज्ञानस्य निरपेक्ष उपायत्वरूप सामर्थ्यं वर्तते। मिथ्याभूतपदार्थ नाशे ज्ञानस्य निरपेक्ष उपायत्वरूप सामर्थ्यमस्ति। समाद्यङ्गकताम्नानात् समाधीनामेव अंगत्वं शान्तो दान्तः इत्यत्र उक्तमस्ति। नधीकर्मसमुच्चयः धीकर्मसमुच्चयवादः नयुक्तः। तर्हि श्रवणादिक्रम उन्निद्र वाक्यज वाक्यं पठितं श्रवणादिक्रमेण श्रवणमनन निध्यासनेन उन्निद्रा सा धीः
वाक्यं पठितं तस्माद् वाक्यात् शब्दबोधो जातः, परन्तु इदं ज्ञानं श्रवणमननिधिध्यासनस्य इदम् एकं वाक्यार्थज्ञानं भवति। तद् ज्ञानं विमोचकं भवति, मोक्षहेतुर्भवति इति सङ्ग्रहश्लोकः।